नमस्ते प्रिय प्रेक्षकाः भगवद्गीता महाभारतस्य भीष्मपर्वणि 18 अध्यायात्मिका पुण्यग्रन्थः भवति। भारतयुद्धः इति विशेषिते कुरुक्षेत्रयुद्धे युद्धोत्सुकाः कौरवपाण्डवसङ्घाः सैन्यानि अक्षौहिण्यश्च समापन्ने सति पार्थसारथिना कृष्णेन अर्जुनं प्रति प्रदत्ताः तत्त्वोपदेशाः एव अस्याः गीतायाः प्रतिपाद्यविषयम्। एते भागाः पश्चात् सञ्जयः धृतराष्ट्रं प्रति विशदीकरणरीत्या एव भगवद्गीतायाम् अवतारयति। भगवता कृष्णेन उपदिष्टः इत्यतः एव भगवद्गीता इति नाम्ना विख्याता भवति। ब्रह्मविद्यां प्रतिपादिता शास्त्रं भवति भगवद्गीता। गीता मे परमा विद्या ब्रह्मरूपा न संशयः। कृष्णशब्दस्य परब्रह्ममिति अर्थः अन्तर्हितः अस्तीति मन्यते। कृषिर्भूवाचकशब्दो नश्च निर्वृतिवाचकः तयोरैक्यं परं ब्रह्म कृष्ण इत्यभिधीयते। उपनिषत्समाना इत्यतः भगवद्गीता उपनिषदित्यपि कीर्त्यते। तद्वत् योगविद्या च भवति। प्रियप्रेक्षकाः, आगामिनि दिनादारभ्य अहं गीतापठनं कर्तुं यत्नं करोमि। भवतः अनुग्रहम् आशीं च याजे। भवदीयः डॉक्टर मारार्जी।